Kiratavarahi Stotram. Devi Kiratavarahi, the most powerful avatarams of Varahi Devi. She is the destroyer of all enemies. Even if the enemies want to harm us, they won't be able to do. If we chant or listen to this, Kiratavarahi Stotram, Sarvashatru Vinashanam, Sarvashatru Vashyam is the power of this stotram. Besides this, the devotee's life will be filled with sacred energies. There will be grace and optimism to life, fortune and abundance to the worshippers, will enlighten our life towards happiness and goodness. Kiratavarahi Stotram. Om Asya Shri Kiratavarahi Stotra Mahamantrasya Durvaso Bhagavan Rishihi Anushtuk Chandaha Shri Kiratavarahi Mudra Rupini Devata Hum Bijam Ram Shaktihi Klim Kilakam मम सर्वशत्रुक्षयार्थं श्रीकिरातवाराहि स्तोत्रजपे विनियोगः उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकराळवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीम् उग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाध्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्तीमट्टहासैर्मुहुर्मुहुः खङ्गं च मुसलं चैव पाशां शोणितपात्रकं दधतीं पञ्चशाकैः स्वै स्वर्णाभरणभूषिताम् गुञ्जामालां शङ्खमालां नानारत्नाविभूषिताम् वैरिपत्नी कण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधोद्धतां प्रजाहन्तृ क्षुरिकेव स्थितां सदा जितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपो गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्ववाराही पतत्यशनया रिपो सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधिविष्णु शिवेन्द्राध्या मृत्युभीतिपरायणा एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपःसाधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगशृङ्गा समेदास्मि मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रोत्रचिरात् प्राणहारिणीम् एवं विदां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराही कुरुनाशनं पातुमिच्छामि वाराही देवी त्वं रिपुकर्मतः मारयाशु महादेवी तत्कथां तेन कर्मणाम् आपदशत्रुभूताय ग्रहोत्ताराजकाश्चया नानाविधाश्च वाराही स्तम्भयाशु निरन्तरं शत्रुग्राम गृहान् देशान् राष्ट्रान्यपि च सर्वदा उच्चाटयाशु वाराही भृकवत् प्रमथाशु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम्
विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्ये तान् प्रमारय हन्तु ते मुसलशत्रून् अशने पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रां वाराहि ते शुभे सिंहदंष्ट्रे पादनकैर्हत्वा शत्रून् सुदुस्सहान् पादैः निपीड्य शत्रूणां गात्राणि महिषो यथा तां ताडयन्ति शृङ्गभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुर्विभाग्यैरचिरात् शत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले एतक्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये ताक्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिरादुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्याये जपद्देवीमाकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्याये जपेद्देवीं जनवश्यमाप्नुयात् दंश्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दुर्वास्यां संस्मरे देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभ इति श्रीकिरातवाराहि स्तोत्रं सम्पूर्णम्। श्रीमात्रे नमः। श्रीगुरुभ्यो नमः।